तस्य शास्त्रत्वं यदस्ति, शास्त्रमुखं यदस्ति, तत्र यः परिश्रमः अस्ति तस्यापि परिचयम् अहं कारयितुं नार्हामि। सङ्गीतमपि अस्ति, तस्य विशिष्य तत्र महती गतिरस्ति। सः यथा शास्त्रविद्वान् तथैव सङ्गीतविद्वान्। सङ्गीत ज्ञानं सरिगम इति स्वराः सन्ति, अनन्तरं रागाः सन्ति इति तावदहं जानामि। इतोपि ज्ञानम् अग्रिमजन्मेन तदनन्तरजन्मनि भवेत् सङ्गीताध्ययनं करणीयम् इति सङ्कल्पः अस्ति। एतादृशदरिद्रः अहं। तस्य सङ्गीतस्य क्षेत्रस्य तदीयं परिचयं सामर्थ्यं च प्रायः परिचाययितुं नार्हामि। छन्दशास्त्रे तस्य विशेषगतिरस्ति, परिश्रमः अस्ति। एवं यमाता राजमानसलगम् इति तावत् जानामि, केषाञ्चित् छन्दसां नामानि जानामि, अनुष्टुप् छन्दसः लक्षणं यदि कश्चित् पृच्छेत् वक्तुं शक्नोमि। इतोप्यधिकं मम सामर्थ्यं तत्रापि नास्ति। एवं गणेशवर्यस्य येषु येषु क्षेत्रेषु प्रवृत्तिः, परिणतिः, सामर्थ्यं, प्रतिभा च अस्ति, तत्र सर्वत्रापि मम शून्यत्वं, तन्नाम सर्वथा स्वरूपयोग्यता राहित्यं। साहित्यकृषिः तेन महती कृषिः कृता। साहित्येपि मम अधिकप्रवृत्तिर्नास्ति। सरलगद्यम् अवलम्ब्य किञ्चित् लिख्यमानमस्ति समययापनाय, किन्तु सा श्लोकरचनादिषु प्रवृत्तिः मम अत्यल्पा अस्ति। एवं गणेशमहोदयः यत्र यत्र विशेषपरिश्रमवान् अस्ति, तेषु सर्वेषु क्षेत्रेषु मम स्वरूपयोग्यता नास्ति। अतः एतादृशः अहं गणेशम् आधिक्येन परिचाययितुं नार्हामि। तथापि आदेशः अस्ति, तदर्थम् उपस्थितः अस्मि। सद्यकाले एव गोखले संस्थायां कश्चन कार्यक्रमः आसीत्। अस्मासु बहवः तत्र उपस्थिताः आसन् इति अहं चिन्तयामि। द्वित्राः सुहृदः तस्य वास्तविकं योग्यं परिचयम् उपस्थापितवन्तः। तस्य श्रवणात् अहं तु नितरां सन्तुष्टः। यानि मुखानि मया न ज्ञातानि, तादृशानि बहूनि मुखानि तत्र ज्ञातानि। अतः तादृशेषु प्रवृत्तिं दर्शयित्वा अस्माभिः सन्तोष्टव्यं। मम मुखात् तादृशपरिचयं प्राप्तुं नार्हन्ति। एवं बहूनि क्षेत्राणि गणेशस्य सन्ति यत्र तस्य प्रतिभा अस्ति, सामर्थ्यमस्ति। विशिष्य उपन्यासादिषु, तन्नाम प्रभाषणादिषु तस्य प्रवृत्तिरस्ति। सूर्यमहोदयः उल्लिखितवान्। सुदीर्घः कन्नडभाषायाः इदमस्ति, भाषणमिति उपन्यासः इति वदामः। विशेषपरिश्रमः। यत्र गणेशवर्यः विषयोपस्थापयति तत्र पूर्वसन्नाहं विना, विषयस्य नावीन्यं विना सः न भाषते। अयम् अनुभवः अस्माकं सर्वेषाम् अस्ति। अतः तावता कालेन यत् भाषणादिकं करणीयमस्ति। विश्वेशं सच्चिदानन्दं वन्देऽहं योऽखिलं जगत् चरीकर्ति बरीभर्ति सञ्जरीहर्ति लीलया सभायै नमः। संस्कृतभारत्याम् अयं कार्यक्रमः अस्ति। त्वयि इदम् उत्तरदायित्वं निविष्टमस्ति इति आदिष्टोऽस्मि। वस्तुतः अस्यां सभायाम् अत्र मञ्चे स्थित्वा भाषणे मम तादृशी अर्हता नास्ति इति नूनं वेद्मि। गणेशाख्यः कश्चन पर्वतः, तत्पर्वतस्य परिचयनकाले पर्वतान्तरेण उक्तम् अयं बालः किमपि न जानामि इति। एतादृशाः विद्वांसः यत्र सन्ति तत्र अयं वस्तुतः यः बालः अस्ति, वस्तुतः कथने तथा समर्थः नास्मि। अथापि संस्कृतभारती नाम अस्मत्सदृशानां तत्
मम गृहे अहं बहुधा कथयामि, मम पत्नी कदाचित् पीडयति, एल्लिगे होग्ता इद्दीरि इत्यादि। मया कथ्यते भवत्याः पितृगृहं यथा अस्ति, ममापि किञ्चित् पितृगृहमस्ति बेङ्गलूरुनगरे, तवरुमने इति, तत्र गन्तव्यमेव भवति। अतः तत् मनसि निधाय इदं कर्म कर्तुम् अहम् उद्यतोऽस्मि। जनार्दन हेगडे वर्येण लिखितानि इमानि पुस्तकानि, तत्र प्रथमस्य पुस्तकस्य संस्कृतेन शब्दनिर्माणम् इति। संस्कृतेन शब्दनिर्माण वस्तुतः येषु दिवसेषु संस्कृते कथं शब्दनिर्माणं कर्तव्यम् इति राष्ट्रे सर्वत्र कार्यशालाः प्रवर्तन्ते, विचाराः प्रवर्तन्ते। वस्तुतः जनार्दन हेगडे वर्यः इदं कर्म आबहोः कालात् कुर्वन्नेव अस्ति। एतस्य पुस्तकस्य आमुखे एव सः लिखति, संस्कृतभारती यदा स्थापिता अभूत् तदानीं नित्यव्यवहार उपयोगिनी कानिचन पदानि सृष्टव्यानि इति चिन्तनमपि प्रवृत्तम्। अत्यन्तं मोदावहम् इदं, तथा च किञ्चित् हृदयं कुञ्चति। यतोहि भगवता मनुना पूर्वमेव व्यपदिष्टं सम्मानात् उद्विजेत् विप्रः इति। विप्रत्वलक्षणं तावत् सम्मानात् दूरगमनमिति। किं कुर्मः? एवं सम्माननम् आपतितं शिरसि, परन्तु संस्कृतभारती संस्था मम मातृभूता संस्था, तस्मात् तया यत्किञ्चित् दीयते तत्सर्वं कृपाशीरूपेण मन्त्राक्षतानां रूपेण एव स्वीक्रियते मया। तदर्थं मित्रवर्येण तथा मम ज्येष्ठभ्रातृसदृशेन जनार्दनवर्येण यद्यद् कथ्यते तत्सर्वमपि निरलङ्कृतम्, अत्यन्तं रसावहं। यतोहि रसोक्तिरिति काचित् विद्यते अलङ्क्रिया भोजेन कथ्यते, तद्विषये यत्र अलङ्कारोऽपि न वर्तते, गुणोऽपि न वर्तते, रीतिरपि न वर्तते, परन्तु महती प्रसक्तिर्रसस्य इति, तथा रसोक्तिमयी काचित् आशीः मयि आपतिता इति तस्मै भूयो भूयोऽपि मम नमस्सुमाञ्जलिं समर्पयामि। तत्र वेदिकायां ये वर्तन्ते ज्येष्ठाः विहिताः सुहृदः, तेभ्यः सर्वेभ्यः तथा भवद्भ्यः भवतीभ्यश्च नमस्काराः। तदुच्यते खलु, बहुकालात् पूर्वम् एकस्मिन् सम्मानसमारम्भे मया कथितं, मया न किञ्चिदपि कृतं, केवलं सन्तोषः एव अनुभूतः इति। येन केनापि सन्तोषार्थं, तेन प्राप्तस्य सन्तोषार्थं यदि सम्मानादिकं क्रियते चेत् तन्मय्यैव तत्सर्वं विहितम् इति मन्ये। यतोहि यत् अत्यन्तं रोचते मम तदेव अहं करोमि, तदेव करिष्यामि, तदेव पूर्वम् अकरवं च। एवं गतेष्वपि जन्मसु तथैव मया कृतमिति भावये। तदर्थम् आनन्दप्राप्तये, आनन्दार्थम् आनन्द एव यत्कृतं तत्र विशेषः न मनागपि विद्यते इति मम प्रामाणिकी मतिः। यतोहि संस्कृतभारती मम शैशवं जानाति। I am in the midst of Sanskrit scholars. They were feeling guilty and feeling that I am misfit in this gathering. I am too small a person compared to Ganesh ji. Because of Ambedkar's Jayanti, they have invited me. He is a role model for me. He is the one who has given me the courage, and this was so hard to accept to come and grace the occasion. Dr. Bhim Rao Ambedkar, what a man he was. His birthday today, his Jayanti, we all should pray and admire for his life, for his contribution, and
all that what he has done for us. He is the architect of the Constitution. You must know that the Constitution is the one which is not amended number of times. All other acts, being a chartered accountant, I can tell you, all the acts are amended number of times. The Constitution is the one, because he had forethought so many things what could be the, I mean, you can imagine 1.4 billion people of different religion, different community, different languages, they are all united because of the Constitution. Because he was, no doubt he was the chairman of the committee, and he had taken utmost care to see that this Constitution is there not for temporary, it is forever. That's the reason I admire him. I had seen that the serial which used to come on Dr. Ambedkar, the way he has undergone the torture, I mean, it is unimaginable. That he was in a community that the water, food, education, dignity, all are denied to him.